सरस्वतीयं विद्यानां देवता ज्ञानदायिनी अस्या वरदहस्तेन ज्ञानवान् खलु मानवः। नमो नमः सर्वेभ्यः। संस्कृत भाषा शिक्षणे सर्वेषां हार्दं स्वागतम्। इदानीम् अस्माकं शिबिरस्य 14 दिनः। वयं बहु अधिकं संस्कृत भाषायाम् अध्ययनं कृतवन्तः। इदानीम् अधुना एकं नूतन अंशं वयं जानीमः। पुरतः, मम पुरतः भ्रमणभाषः अस्ति। पुरतः, पुरतः, मम पुरतः भ्रमणभाषः अस्ति। गृहस्य पुरतः वृक्षः अस्ति। गृहस्य पुरतः स्तम्भः अस्ति। मन्दिरस्य पुरतः आपणम् अस्ति। मन्दिरस्य पुरतः भक्तः अस्ति। विद्यालयस्य पुरतः गृहम् अस्ति। विद्यालयस्य पुरतः मन्दिरम् अस्ति। विद्यालयस्य पुरतः शाका आपणम् अस्ति। पुरतः, कस्य पुरतः किम् अस्ति? पुरतः। एतस्य अभ्यासं वयं कुर्मः। कस्य पुरतः? पर्वतस्य पुरतः वृक्षः अस्ति। मन्दिरस्य पुरतः नदी अस्ति।
पुरतः पुरतः इति ज्ञातं वा? पुरतः मम गृहस्य पुरतः मार्गः अस्ति। गृहस्य पुरतः वृक्षः अस्ति। पीपीटी दर्शयामि अहं। पीपीटी मध्ये पश्यतु। पुरतः शालायाः पुरतः स्तम्भः अस्ति। पश्यतु पुरतः एकं चित्रं दृश्यते। पीपीटी मध्ये किम् अस्ति? एकं चित्रम् अस्ति। चित्रे पश्यतु, सः केशवः। केशवस्य पुरतः शकटः अस्ति। शकटः केशवस्य पुरतः। कस्य पुरतः? केशवस्य पुरतः शकटः अस्ति। केशवस्य पुरतः किमस्ति? शकटः अस्ति। केशवस्य पुरतः एकः लघु बालकः अपि अस्ति। बालकः केशवस्य पुरतः बालकः अस्ति। पुरतः कस्य पुरतः? केशवस्य पुरतः। मन्दिरस्य पुरतः मनुष्यः अस्ति। मन्दिरं दृश्यते वा? मन्दिरं मन्दिरस्य पुरतः मनुष्यः अस्ति। मन्दिरस्य पुरतः स्तम्भः अस्ति। विद्युत् स्तम्भः दृश्यते वा? मन्दिरस्य पुरतः स्तम्भः अस्ति। तत्पश्चात् किं? पृष्ठतः तस्य पृष्ठतः कस्य पृष्ठतः? केशवस्य पृष्ठतः वसति मन्दिरम् अस्ति। पुरतः पृष्ठतः पुरतः पृष्ठतः केशवस्य पृष्ठतः वसति मन्दिरम् अस्ति। लिखितमस्ति भित्तिका उपरि वसति मन्दिरम्। तस्य पृष्ठतः वसति मन्दिरम् अस्ति। तस्य दक्षिणतः दक्षिणतः किमस्ति? तस्य दक्षिणतः देवालयः अस्ति। दक्षिणतः देवालयः दक्षिणतः दक्षिणतः तस्य दक्षिणतः देवालयः अस्ति। तस्य वामतः वृक्षः अस्ति। तस्य वामतः वृक्षः अस्ति। तस्य दक्षिणतः मन्दिरम् अस्ति। तस्य वामतः वृक्षः अस्ति। पुरतः पृष्ठतः दक्षिणतः वामतः शाला अस्ति। शालायाः पुरतः स्तम्भः अस्ति। शालायाः पृष्ठतः क्रीडाङ्गणम् अस्ति। शालायाः दक्षिणतः मार्गम् अस्ति। शालायाः वामतः मन्दिरम् अस्ति। देवालयः देवालयस्य उपरि किं वर्तते? कलशः। कः अपि देवालये यदि अस्ति तर्हि देवालयस्य उपरि किम् अस्ति? कलशः। देवालयस्य उपरि कलशः अस्ति। कस्य उपरि कलशः अस्ति? देवालयस्य उपरि कलशः अस्ति।
शकटस्य अधः शुनकः अस्ति। शकटस्य अधः, अधः दृश्यते वा शुनकः? शकटस्य अधः शुनकः अस्ति। मम अधः आसनम् अस्ति। मम उपरि व्यजनम् अस्ति। उपरि अधः, उपरि अधः, उपरि किम् अधः किम्? उपरि मन्दिरस्य उपरि कलशः अस्ति। मन्दिरस्य अधः, अधः किं दृश्यते? मन्दिरस्य अधः किमपि दृश्यते वा? मन्दिरस्य अधः भूमिः अस्ति। शकटस्य अधः श्वानः अस्ति। एतावत् पुरतः पृष्ठतः, दक्षिणतः वामतः, उपरि अधः एतस्य अभ्यासं वयं कुर्मः। इदानीं पीपीटी पश्यतु। एका अन्या पीपीटी अहं दर्शयामि। पीपीटी नास्ति वा? एक निमेष, पीपीटी अहम् अन्वेषणं करोमि। एक निमेष पश्यतु। गृहस्य पुरतः वृक्षः अस्ति। गृहं दृश्यते वा? गृहं, गृहस्य पुरतः किं दृश्यते? वृक्षः। गृहस्य पुरतः वृक्षः अस्ति। गृहस्य वामतः, वामतः किं दृश्यते? गृहस्य वामतः अत्र किं लिखितम् अस्ति? उद्यानं। परन्तु उद्यानम् अस्ति वा? गृहस्य वामतः किं दृश्यते? वामतः, गृहस्य वामतः कुक्कुटः अस्ति। गृहस्य वामतः किम् अस्ति? कुक्कुटः अस्ति। बालकः वृक्षस्य उपरि अस्ति। अस्ति वा? बालकः दृश्यते? बालकः वृक्षस्य उपरि नास्ति। वृक्षस्य उपरि कः अस्ति? मर्कटः। वृक्षस्य उपरि मर्कटः अस्ति। वृक्षस्य उपरि, उपरि, वृक्षस्य उपरि मर्कटः अस्ति। वृक्षस्य अधः वृद्धः अस्ति। वृद्धः अस्ति वा? युवकः अस्ति? युवकः। वृक्षस्य अधः कः अस्ति? वृक्षस्य अधः युवकः अस्ति। मनुष्यः अस्ति। वृक्षस्य अधः मनुष्यः अस्ति। अधः, वृक्षस्य अधः तरुणः अस्ति। वृक्षस्य अधः मानवः अस्ति। वृक्षस्य अधः कः अस्ति? वृक्षस्य अधः पुरुषः अस्ति। गृहस्य पृष्ठतः मार्गः अस्ति। अस्ति वा? नास्ति। गृहस्य पृष्ठतः पर्वतः अस्ति। गृहस्य पृष्ठतः, पृष्ठतः, गृहस्य पृष्ठतः पर्वतः अस्ति। बालकस्य हस्ते नारिकेलफलम् अस्ति। अस्ति वा? न, नास्ति। बालकस्य हस्ते किमस्ति? काष्ठः। बालकस्य हस्ते लगुडः। बालकस्य हस्ते किमस्ति? लगुडः अस्ति। बालकस्य हस्ते लगुड, लगुडम् अस्ति। काष्ठम् अस्ति। यष्टिकाम् अस्ति। बालकस्य हस्ते किमस्ति? लगुडम् अस्ति। एवं गृहस्य
पुरतः, गृहस्य पुरतः किं दृश्यते? वृक्षः। गृहस्य पुरतः मनुष्यः। गृहस्य पुरतः कुक्कुटः। गृहस्य पृष्ठतः किमस्ति? गृहस्य पृष्ठतः पर्वतः अस्ति। गृहस्य वृक्षस्य उपरि मर्कटः अस्ति। वृक्षस्य अधः मनुष्यः अस्ति। गृहस्य वामतः कुक्कुटः अस्ति। गृहस्य वामतः कुक्कुटः अस्ति। एतावत् ज्ञातं वा? सर्वेपि जनाः इदानीं पीपीटी आवश्यकी नास्ति, अहं निष्कासयामि। पश्यतु, इदानीं वदतु सर्वेपि जनाः। पुरतः पृष्ठतः, वामतः दक्षिणतः, उपरि अधः, एतावत्। ज्ञातम्, अवगतं, परन्तु वदतु कथं वक्तुं शक्नोति इति अहं ज्ञातुम् इच्छामि। कः वदति? उर्मिला भगिनी वदतु कृपया। अनम्यूट करोतु भगिनी। वदतु। क्या बोलने का है? तू पृष्ठतः, पृष्ठतः, पुरतः, उपरि, अधः। भवत्याः उपरि किमस्ति? भवत्याः अधः किमस्ति? पर्यङ्कः अस्ति वा? भवती कस्य उपरि उपविशति? पर्यङ्क उपरि उपविशति वा? आसन्दे उपविशति? अधः, उपरि। उपरि किमस्ति? उपरि दीपदण्डः अस्ति वा? दीपगोलः अस्ति वा? किमस्ति? पृष्ठतः, पश्यतु, पृष्ठतः भित्तिका। अहमस्मि, मम पृष्ठतः किमस्ति? भित्तिका अस्ति। मम पृष्ठतः किं दृश्यते? भित्तिका। मम पृष्ठतः भित्तिका अस्ति। उर्मिला भगिनी, भवत्याः पृष्ठतः किमस्ति? अस्तु भगिनी, धन्यवाद भगिनी। इदानीं कः वदति? दीपक महोदयः वदतु कृपया। पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा। पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्। सुन्दरं, सुन्दरं, बहु सुन्दरं। रामरक्षा इत्यस्य स्तोत्रं महोदयः वदति, बहु सुन्दरं। धन्यवाद महोदयः, अतीव सुन्दरम्। एतावत् वयं वक्तुं शक्नुमः। मम पुरतः किमस्ति? मम गृहस्य पुरतः किमस्ति? मम गृहस्य पुरतः वाहनम् अस्ति। मम गृहस्य पुरतः वृक्षः अस्ति। मम गृहस्य दक्षिणतः मन्दिरम् अस्ति। एतावत् वयं। रोहित महोदयः वदतु कृपया। मम उपरि व्यजनम् अस्ति। मम अधः भूमिः अस्ति। मम पृष्ठतः भित्तिका अस्ति। मम पुरतः भित्तिका च अस्ति। मम वामः दक्षिणतः भित्तिका अस्ति। मम वामः च भित्तिका अस्ति। सम्यक्, उत्तमं, बहु उत्तमं। धन्यवाद महोदयः। एतावत् कः अपि किमपि वक्तुं शक्नोति? अस्माकं गृहस्य पुरतः किमस्ति? मन्दिरस्य पुरतः किमस्ति?
विद्यालयस्य पुरतः, विद्यालयस्य पृष्ठतः, मम पुरतः, भवतः पुरतः, भवत्याः पुरतः, षष्ठी इत्यस्य प्रयोगम् आवश्यकम् अस्ति। मम पुरतः, मम पृष्ठतः, मम दक्षिणतः, मम वामतः, मम उपरि, मम अधः अथवा भवतः पुरतः। वयम् अस्माकं पुरतः किम् अस्ति? मम पुरतः चषकः अस्ति। चषकः यदि मम पुरतः अस्ति तर्हि वदामि मम पुरतः चषकः अस्ति। इदानीं पश्यतु अङ्कनी, मम पुरतः किम् अस्ति? अङ्कनी अस्ति। मम पुरतः अङ्कनी दृश्यते वा? अङ्कनी अस्ति। मम पुरतः अङ्कनी अस्ति। मम पृष्ठतः, इदानीं पश्यतु मम पृष्ठतः किम् अस्ति? पुनः अङ्कनी अस्ति। मम पृष्ठतः, मम पृष्ठतः पुस्तकम् अस्ति। पृष्ठे मम पृष्ठतः पुस्तकम् अस्ति। दृश्यते? मम पृष्ठतः पुस्तकम् अस्ति। मम पुरतः लेखन पत्रिका अस्ति। लेखन पुस्तिका, मम पुरतः किम् अस्ति? लेखन पुस्तिका अस्ति मम पुरतः। मम उपरि, मम उपरि लेखन पुस्तिका अस्ति। मम उपरि लेखन पुस्तिका अस्ति। पुरतः पृष्ठतः, उपरि अधः, अधः मम अधः आसन्दः अस्ति। मम अधः आसन्दः अस्ति। यदि कः अपि उच्चासने उपविशति, बालासाहेब महोदय अस्ति, पश्यतु उच्चासने उपविशति, अतएव कः वदति बालासाहेब महोदय? मम अधः उच्चासनम् अस्ति। बालासाहेब महोदयः किं वदति? मम अधः उच्चासनम् अस्ति। यदि कः अपि सुखासन्दे वसति, सुखासन्दे यदि कः अपि उपविशति तर्हि कः वदति? मम अधः सुखासन्दः अस्ति। सुखासन्दः। चिन्तयतु कः अपि पर्यङ्के उपविशति, पर्यङ्कः, तर्हि किं वदति? मम अधः पर्यङ्कः अस्ति। मम अधः पर्यङ्कः अस्ति। उपरि किम् अस्ति? आकाशः अस्ति। उपरि खगः अस्ति। वृक्षस्य उपरि खगः उपविशति। वृक्षस्य उपरि कः उपविशति? वृक्षस्य उपरि खगः उपविशति। इदानीं ज्ञातवन्तः वा सर्वेपि जनाः? पुरतः पृष्ठतः, उपरि अधः, दक्षिणतः वामतः। मम दक्षिणतः किम् अस्ति? मम दक्षिणतः किं नास्ति? मम वामतः किम् अस्ति? मम वामतः किं नास्ति? मम दक्षिणतः सङ्गणकः अस्ति। मम दक्षिणतः इदानीं न दृश्यते, परन्तु मम गृहे मम दक्षिणतः सङ्गणकः अस्ति। मम वामतः मन्दिरम् अस्ति, गणपति मन्दिरम् अस्ति, गणपति उपविशति। मम वामतः गणपति अस्ति। एतावत्। पश्यतु अत्र रेड्मी लिखितमस्ति। अत्र किमस्ति? रेड्मी महोदय किं छाया भगिनी अस्ति वा? नाम न अस्ति, परन्तु स्क्रीन् उपरि दृश्यते नीलवर्णस्य, नीलवर्ण अस्ति। किं तस्य पृष्ठतः किम् अस्ति? गवाक्षं, वातायनम् अस्ति। रेड्मी स्क्रीन् उपरि दृश्यते वा? भगिनी उपविशति,
च स्क्रीन् उपरि रेड्मी इति लिखितमस्ति। तर्हि सा किं वदति? मम दक्षिणतः गवाक्षः अस्ति। दीपक महोदय अस्ति। वामतः का आगच्छति? महिला आगच्छति। वामतः दीपक महोदयस्य गृहे अहं द्रष्टुं शक्नोमि। वामतः महिला आगच्छति, सा गतवती। इदानीं सा नास्ति, सा गतवती। एतावत् वयं वाक्यानि वक्तुं शक्नुवन्तः वा? सर्वे जनाः अंशं अवगतं वा? ज्ञातवन्तः सर्वेपि जनाः? आम्, सम्यक्। अग्रे पश्यतु। अग्रे नूतन अंशमस्ति, तस्य अभ्यासं वयं कुर्मः। पीपीटी दर्शयति न वा? पीपीटी दर्शयामि अहम्, एक निमेष। पश्यतु। शीघ्रं मन्दम् उच्चैः शनैः। अश्वः शीघ्रं गच्छति। अश्वः कथं गच्छति? अश्वः शीघ्रं गच्छति। कूर्मः मन्दं गच्छति। शशः शीघ्रं धावति। शशः कथं धावति? शीघ्रं धावति। हरिणः मृगः कथं धावति? मृगः शीघ्रं धावति। बालकः कथं धावति? बालकः शीघ्रं धावति। बालकः शीघ्रं धावति। अश्वः शीघ्रं गच्छति। मनुष्यः शीघ्रं धावति। वृद्धः मन्दं गच्छति। वृद्धः मन्दं धावति। वृद्धः मन्दं गच्छति। मनुष्यः शीघ्रं गच्छति। माता शीघ्रं चलति। शिशुः मन्दं चलति। अध्यापिका शीघ्रं वदति। छात्रः मन्दं वदति। शीघ्रं मन्दं, शीघ्रं मन्दं, शीघ्रं मन्दम् इति कः अपि वदति वा? शीघ्रं किं, मन्दं किम् इति कः वदति? शीघ्रं मन्दं। कः शीघ्रं चलति, कः मन्दं चलति? सिंहः शीघ्रं धावति। गजः मन्दं चलति। मृगः शीघ्रं धावति। शशकः शीघ्रं धावति। कूर्मः मन्दं चलति। धेनुः मन्दं चलति। अजा शीघ्रं धावति। रेलयानं शीघ्रं धावति। लोकयानं मन्दं धावति। अहं शीघ्रं लिखामि। मम पुत्रः मन्दं लिखति। बालकः शीघ्रं भोजनं खादति। वृद्धः मन्दं भोजनं खादति। शीघ्रं मन्दं। माता शीघ्रं जागृति। बालिका शीघ्रं न जागृति। बालिका मन्दं जागृति। शीघ्रं मन्दम्। माता शीघ्रं स्वयंपाकं करोति। माता शीघ्रं भोजनं पचति। माता शीघ्रं रोटिका निर्माति। पुत्री
मंदम रोटिका निर्माति। वायुचुल्लिः शीघ्रं चलति। अग्निचुल्लिः मंदं चलति। शीघ्रं मंदं ज्ञातं वा? शीघ्रं मंदम् अंशं ज्ञातवन्तः वा सर्वेपि जनाः? शीघ्रं मंदम्। अधिक उदाहरणानि, इतोपि अधिक उदाहरणानि आवश्यकि वा? अस्तु। उच्चैः शनैः पश्यतु, बालकः उच्चैः हसति, सिंहः उच्चैः गर्जति, बालिका शनैः गायति। उच्चैः। आकाशे मेघाः उच्चैः गर्जन्ति, मेघः उच्चैः गर्जति। वायुः वर्षाकाले वायुः उच्चैः वहति। लता मंगेशकर उच्चैः गीतं गायति। लता मंगेशकर उच्चैः गीतं गायति। मोहम्मद रफी शनैः गीतं गायति। उच्चैः शनैः, उच्चैः शनैः। बालकः उच्चैः रुदति, बालिका शनैः रुदति। मनुष्यः उच्चैः हसति, पुरुषः उच्चैः हसति, महिला शनैः हसति। उच्चैः शनैः। छात्रः उच्चैः श्लोकं पठति, विद्यार्थिनी शनैः श्लोकं पठति। उच्चैः शनैः इति ज्ञातं वा? माला शनैः गीतं गायति। वायु उच्चैः वहति। सिंहः कथं गर्जति? सिंहः उच्चैः गर्जति। मेघः कथं गर्जति? मेघः उच्चैः गर्जति। वायुः कथं वहति? वायुः मंदं वहति। बालकः कथं चलति? बालकः मंदं मंदं चलति। मनुष्यः कथं चलति? मनुष्यः शीघ्रं चलति। बालकः मंदं चलति। रेलयानम् उच्चैः ध्वनि करोति। विमानयानम् उच्चैः ध्वनिः करोति। विमानयानस्य रवः कथमस्ति? उच्चैः अस्ति, बहु उपरि अस्ति, तर्हि अत्र अधः ध्वनि करणे आगच्छति। अर्थात् किं? विमानयानः कथं रवः करोति? विमानयानः उच्चैः रवः करोति। लोकयानं शनैः रवः करोति। रेलयानम् उच्चैः रवः करोति। 2-3 किलोमीटर पर्यन्तं रेलयानस्य रवः वयं श्रोतुं शक्नुमः। 2-3 किलोमीटर दूरतः अपि रेलयानस्य ध्वनि करणे आगच्छति। अतएव रेलयानः कथं रवः करोति? रेलयानः उच्चैः रवः करोति। लोकयानं शनैः रवः करोति। कारयानं शीघ्रं धावति। द्विचक्रिका शनैः चलति। कारयानं शीघ्रं धावति। द्विचक्रिका शनैः
चलति। एतावत् उच्चैः नीचैः शनैः शीघ्रं मन्दम् एतस्य वयम् अभ्यासं कुर्मः। ज्ञातं वा इति अंशम्? समस्या अस्ति वा? उच्चैः नीचैः शीघ्रं मन्दं बालकः कथं चलति? बालकः मन्दं चलति। पुरुषः कथं धावति? पुरुषः शीघ्रं धावति। छात्रः उच्चैः हसति। शिक्षिका उच्चैः वदति। छात्राः न शृण्वन्ति, अतएव शिक्षिका कथं वदति? उच्चैः वदति। बालकः उत्तरं कथं ददाति? शनैः ददाति। यदा छात्रा प्रश्नं पृच्छति तदा बालकः उत्तरं कथं ददाति? शनैः ददाति। अवगतं वा? सर्वेपि जनाः ज्ञातवन्तः वा? इदानीम् अस्माकं समीपे समयस्य अभावः अस्ति। श्वः अस्माकं कार्यक्रमः अस्ति। श्वः अस्माकं कार्यक्रमः अस्ति। कार्यक्रमे गुरुप्रसाद महोदयः सूत्रसञ्चलनं करोति। वाणी महोदया देव्यपरा समापन स्तोत्रं वदति। भाविका बोरसे महोदय श्री गणेश विषय कथयति। सोनाली भगिनी रामरक्षा स्तोत्र वदति। भारती महोदया गीतं गायति। अरुण लेंडे महोदय चरपट पंजरिका वदति स्तोत्रम्। अदिति भगिनी द्वादश ज्योतिर्लिंगानि। राजेंद्र महोदयः भवानी अष्टकं वदति। राउत ज्ञानेश्वर महोदय अन्नपूर्णा स्तोत्रं वदति। गणेश पाटिल महोदय देशभक्ति गीतं वदति। सुजाता भगिनी वृक्ष विषये कथयति। छाया भगिनी ध्येय मंत्रं वदति। इतोपि अधिकं अस्ति वा अनिता? इतोपि गजेंद्र कुलकर्णी महोदयः श्रीमद्भगवद्गीता पठति। श्री कृष्णवाणी महोदया समानमस्तु भोजनम् एका कथा कथयति। सोनाली भगिनी नारायणोपनिषद वदति। सुषमा भगिनी संख्या वदति। बालासाहेब राठौर महोदयः मधुराष्टकं वदति। अनिता भगिनी सरस्वती प्रार्थना वदति। धनश्री महोदया त्रिकाल संध्या वदति। ज्ञानेश खौले गीता तीसरा अध्याय वदति। संतोष मोरः वसुदेव सुतं च शांताकारं। नचिकेत महोदय आभार प्रदर्शनं करोति। संदीप महोदय सुभाषित माला वदति। मनीषा शेटे भगिनी संख्या वदति। गौतमी चौहान आभार वदति। ज्योति चौधरी भगिनी गीता प्रथम अध्याय। श्रद्धा वडकर भगिनी गीता द्वितीय अध्याय। इदानीं किम् अस्ति? प्रति व्यक्ति केवलं 2 श्लोकं वदतु। केवलं 40 निमेष समयः अस्ति। फर्स्ट उत्कर्ष महोदय प्रथम अध्याय। आम महोदय आमां। तर्हि यदि अस्माकं समयः समाप्तं भवति तर्हि किं करोतु? पुनः लिंक टच कृत्वा पुनः ज्वाइन भवतु। 40 निमेष मध्ये यदि कार्यक्रम समाप्त न भवति तर्हि पुनः ज्वाइन करोतु। सर्वेपि जनाः अतिथि महोदयस्य आगमनम् अपि भवति। इदानीं समयः समाप्तं भवति, अतएव पसायदान संस्कृत मध्ये नास्ति। संस्कृत मध्ये उर्मिला भगिनी केवलं संस्कृत मध्ये वक्तव्यं, मराठी हिंदी इंग्लिश न।